Krishna. Today is the occasion of Gita Jayanti, so I am reciting some Bhagavad Gita shlokas. First chapter. Dharmakshetre Kurukshetre Samaveta Mamaka Pandavacheva Kim Akurvata Sanjayam. Second chapter. Dehinosmin yadha dehe kaumaram yavvanam jara tata dehantara praptir धीरस्तत्र न मुह्यति. मात्रास्पर्शास्तु कौन्तेय शीतोष्णा सुखदुःखदा आगमापायनो नित्यस्तां तितिक्षस्व भारत. नाजायते मृजते वा कदाचिन् नायं भूत्वा न भविता न भूयात्. अजो नित्यं शाश्वतानं पुराणो न हन्यते हन्यमाने शरीरे. Third chapter. कामयेषा क्रोधयेषा रजोगुणोऽसमुद्भवः महाशन महापाप्मा विद्येनमिह वैरिणम्. Fourth chapter. एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टा परन्तप. यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं. परित्राणाय साधूनां विनाशनाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे. चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारम् अपि मां विद्धि अकर्तारम् अव्ययम्. तद्विधि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षान्ति ते ज्ञानीनास्तत्त्वदर्शन. Fifth chapter. विद्यवनया सम्पन्ने ब्राह्मणे गविहस्तिनि सुनीचैव च पाके च पण्डिता समदर्शन. भोक्तारां यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमुक्षति. Sixth chapter. युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः. Seventh chapter. भूमिरपो नलवायुखं मना बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृति अष्टधा. Eighth chapter. यं यं वापि स्मरन् भावं त्यजति यन्ते कलेवरं तं तं एवैति कौन्तेय सदा तद्भावभावितः. Ninth chapter. मयाध्यक्षेण प्रकृति सूयते साचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते. अवजानान्ति मामूढा मानुषं तनुमाश्रितं परं भावम् अजानन्तो मम भूता महेश्वरम्. यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम्. सततं कीर्तयन्तो मां यतन्तश्च दृढाव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते. पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्ति उपाहृतम् अश्नामि प्रयतात्मनः. मन्मना भव मद्भक्तो मद्भक्ता सङ्गवर्जितः निर्वैरा सर्वभूतेषु आत्मानं मत्परायण. 10th chapter. अहं सर्वस्य प्रभुः मत्ता सर्वं प्रवर्तते इति मत्वा भजन्ते मां बोधाभावसमन्वितः. मच्चित्ता मद्गतप्राणा बोधयन्ता परस्परं कथयन्तश्च मां नित्या तुष्यन्ति च रमन्ति च. तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते. तेषाम् एवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयामि आत्मभावस्थो ज्ञानदीपेन भास्वता. 11th chapter. मत्कर्म कृन् मत्परमो मद्भक्ता सङ्गवर्जितः निर्वैरा सर्वभूतेषु एमेति पाण्डवा. 12th chapter. अद्वैष्टा सर्वभूतानां मैत्रा करुण एव च निरमुमो निरङ्कार समदुःखा सुखाक्षमी. 13th chapter.
अमानित्वम् अडम्बित्वम् अहिंसा शान्तिराजवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रह 14th chapter मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीतैतान् ब्रह्मभूयाय कल्पते 14th chapter ममैवांशो 15th chapter ममैवांशो जीवलोके जीवभूता सनातनः मनःस्यस्तानि इन्द्रियाणि प्रकृतिस्थानि कर्षति 16th chapter त्रिविधं नरकस्येदं द्वारं नाशनम् आत्मनः कामक्रोधस्तथा लोभस्तस्मात् एतत्त्रयं त्यजेत् 17th chapter विद्धिहीनम् अश्रुष्टानं मन्त्रहीनम् अदक्षिणम् श्रद्धाविरहितं यज्ञं तामसं परिचक्षते 18th chapter मन्मना भव मद्भक्तो मद्भक्ता संगवर्जितः निर्वैरा सर्वभूतेषु 18th chapter मन्मना भव मद्भक्तो मद्भक्ता संगवर्जितः मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यन्ते प्रतिजानी प्रयोसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धनः तत्र श्रीर्विजयोर्भूतिर्ध्रुवा नीतिर्मतिर्मम हरे कृष्ण।